प्लीज् लैक् एण्ड् सब्स्क्रैब्शस् क्लासिक्स् देल् श्रीदत्तात्रेयाय नमः आदौ ब्रह्ममुनीश्वरं हरिहरं सत्त्वं रजस्तामसं ब्रह्माण्डं च त्रिलोकपावनकरं भक्तानामभयार्थरूपसहितं सोऽहं स्वयं भावयं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् विश्वं विष्णुमयं स्वयं शिवमयं ब्रह्मा मुनीन्द्रोमयं ब्रह्मेन्द्रादिसुरागणार्चितमयं सतत्यं समुद्रोमयं सप्तं लोकमयं स्वयं जनमयं मध्यादिवृक्षोमयम् सोऽहं दत्तदिगम्बरं वसतु मे चितिते महत्सुन्दरम् ऋषिगणं वेदोक्तमार्गे स्वयं वेदं शास्त्रपुराणपुण्यकथितं ज्योतिस्वरूपं शिवम् एवं शास्त्रस्वरूपया त्रयगुणैस्त्रैलोक्यरक्षाकरं सोऽहं दत्तदिगम्बरं वसतु मे चितिते महत्सुन्दरम् उत्पत्तिस्थितिनाशकारणकरं कैवल्यमोक्षप्रदं कैलासादिनिवासिनं शशिधरं रुद्राक्षमारागलं हस्ते चापधनुश्चराश्च मुसलं खट्वाङ्गचरमादरं सोऽहं दत्तदिगम्बरं वसतु मे चितिते शुद्धं चितितमयं सुवर्णमयदं बुद्धिं प्रकाशोमयम् भोग्यं भोगमयं निराहतमयं मुक्तिप्रसन्नोमयं दत्तं दत्तमयं दिगम्बरमयं ब्रह्माण्डसाक्षात्करं सोऽहं दत्तदिगम्बरं वसतु मे चितिते महत्सुन्दरं सोऽहं रूपमयं परात्परमयं निस्सङ्गनिर्लिप्तकं नित्यं शुद्धनिरञ्जनं निजगुरुं नित्योत्सवं मङ्गलम् सत्यं ज्ञानमनन्तब्रह्महृदयं व्याप्तं परो दैवतं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् काषायं करदण्डधारपुरुषं रुद्राक्षमालागलं भस्मोद्धृतलोचनं कमलजं कोलाहापुरीवीक्षणं काशीस्नानजपादिकं यदि गुरुं तन्माहुरीवासितम् सोऽहं दत्ततदिगम्बरं वसुमे चितिते महत्सुन्दरं कृष्णातीरनिवासिनं निजपदं भक्तार्थसिद्धिप्रदम् मुक्तिं दत्ततदिगम्बरं यतिगुरुं नास्तीति लोकाञ्जनं ससत्यं ससत्यमससत्यलोकमहिमा प्राप्तव्यभाग्योदयं सोऽहं दत्ततदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीदत्ताष्टकं सम्पूर्णम् श्रीगुरुदत्तात्रेयार्कणमस्तु